विशाखे, श्वः परीक्षा अस्ति। किं पुनरावृत्तिः कृता? आम्, मया ते सर्वे पाठाः सम्यक् आवृत्ताः, अतः परीक्षाविषये निश्चिन्ता अस्मि। सत्यं, कर्मणा एव नरः सफलताम् आप्नोति। किं न पठिता? कथासरित्सागरात् सङ्कलिता एषा कथा। अद्य कक्षायाम् आचार्य पठिष्यति। अहं तु सर्वदा गृहात् पूर्वमेव पठित्वा विद्यालयम् आगच्छामि। यत्र शङ्का भवति तत् शब्दं चिह्नितं करोमि। तर्हि वद, अस्मिन् चित्रे किमर्थम् एकः ऋषिः, एका बलागा च चित्रिता? वदामि। ऋषिः क्रुद्धः भूत्वा बलाकां पश्यति। बलागा च दग्धा भूत्वा भूमौ पतति। अहो, ऋषेः तपसः प्रभावः। परन्तु सेवायाः महत्त्वं तपसः अपि अधिकतरम्। पठामस्तावत् एतादृशीं ज्ञानवर्धिनीं कथाम्।